कामासिकाष्टकम्। श्रीमान् वेंकटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी तपनेन्द्वग्निनयनः तापानपचिनो पुनः तापनीयरहस्यानां सारः कामासिका हरिः आकण्ठमादिपुरुषं कण्ठीरमुपरि कुण्ठितारातिम् वेगोपकण्ठसङ्कात् विमुक्तवैकुण्ठ बहुमतिमुपासे बन्धुमखिलस्य जन्तो बन्धुरपर्यङ्कपन्तरमणीयम् विषमविलोचननीडे वेगवती पुलिनकेलिनरसिंहम् स्वस्थानेषु मरुद्गणान्नियमयम् स्वाधीन सर्वेन्द्रियः पर्यङ्कस्थिरधारणा प्रकटितः प्रत्यङ्मुखावस्थितिः प्रायेण प्रणुपे दुषां प्रभुरसौ योगं निजं शिक्षयन् कामानातनुतादशेष जगताम् कामाशिका केसरी विकस्वरणकस्वरक्षतहिरण्यवक्षस्थली निरर्गलविनिर्गलद्रुधिरसिन्धुसन्ध्यायिता अवन्तु मदनाशिका ममृत पञ्चवक्त्रस्य माम् अहं प्रतमिकामितः प्रकटिता हवा बाहवः छटापटलभीषणे सर्वसाट्टहासोद्भटे स्फुरत्कृति परिस्फुटद्भुकुटिकेऽपि वक्त्रे कृते कृपाकपटके सरिन्दनुजडिम्बदत्तस्तनाम् सरोजसदृशा दृशा व्यदि विषज्यते व्यज्यते त्वयि रक्षति रक्षकैः किमन्यैः त्वयि च रक्षति रक्षकैः किमन्यैः इति निश्चितदीः श्रयामि नित्यम् नृहरे वेगवती तथाश्रयं त्वाम् त्वयि रक्षति रक्षकैः किमन्यैः त्वयि च रक्षति रक्षकैः किमन्यैः इति निश्चितदीः श्रयामि नित्यम् नृहरे वेगवती तथाश्रयं त्वाम् इत्थं स्तुतः स गृहाष्टभिरेशपत्यैः श्रीवेङ्कटेशरचितैः स्त्रिगहेन्द्रमन्द्यः दुर्दान्तगौरदुरितद्विरदेन्द्रभेदी कामाशिका नरहरिर्वितनोतु कामान् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।